रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च श्रीकण्ठाय च नमः श्रवणे संयुक्तकेशाय च नमः सहस्राक्षाय च शिवसंपदे च नमो गिरिजाय च शिवभिष्टाय च नमो मेघुष्टमाय च शुभरे च नमो हस्ताय च वामनाय च नमो बृहदे च वर्षीयसे च नमो वृद्धाय च संवृद्धने च नमो अग्र्याय च प्रथमाय च नम आशवे च शिवाय च नमः शीघ्रियाय च शीघ्राय च नम ऊन्याय च वस्त्रन्याय च नमः स्रोतस्याय च प्रीत्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च वकल्भाय च नमो जघन्याय च बुद्धियाय च नमः श्रोभ्याय च प्रतिशल्याय च नमो याम्याय च क्षेम्याय च नमो